श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकम्। श्रीगरुडदण्डकस्थः द्वितीयश्लोकः। आदौ श्लोकानुसन्धानम्। गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीढे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्तना भोगगाढोपगूढ स्फुरत्कण्टकव्रातवेधव्यथा वेपमानद्विजिह्वाधिपाकल्पविस्फार्यमाण स्फटावाटिकारत्नरुचिश्चटाराजिनीराजितं कान्तिकल्लोलिनीराजितम्। गरुडम् ईडे ईडस्तुतौ इति धातुः। ईडे इत्युक्ते स्तोत्रं करोमि, स्तौमि इत्यर्थः। कीदृशं गरुडम् ईडे इत्यत्र अन्यपदानाम् अन्वयः। श्लोके पदानि द्राघिष्टानि तथापि अर्थबोधनानन्तरं कवेः कल्पनाशक्तेः काष्ठा दृश्यते। तत् कथमिति जानीमः वयमधुना। प्रतिपदार्थः प्रथमपदं तावत् अखिलवेदनीडाधिरूढम् इति। समस्ताः वेदाः एव तस्य नीडं, पक्षिणां गृहं, पक्षिवासस्थानं यद्भवति नीडपदेन उच्यते। अखिलवेदाः एव नीडायन्ते एतस्य गरुडस्य। तदेव तस्य गृहं, तद्गृहम् अधिरूढं निवसन्तम् इत्यर्थः। एवञ्च द्वितीयं पदम् ईषद् दीर्घः शब्दः अयम्। द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्दम् इति द्वितीयं पदम्। अत्र पदशः अर्थः कः इति पश्यामश्चेत् द्विषाः नाम शत्रवः, तेषां पीडनं, पीडनं नाम शोषणं, तेन उत्कण्ठितः उत्साहितः। अकुण्ठ शब्दस्य बाधितः इत्यर्थः। अकुण्ठ इत्यनेन अनवरोधितः, अबाधितः इति अर्थः। वैकुण्ठः श्रीमन्नारायणः तं पीठीकृतस्कन्दः, स्वस्कन्दे स्थापितः, आरोपितः, उपवेशितः इति तादृशं गरुडं नमामि ईडे इति अत्र सारः अस्य पदस्य। श्लोकस्थः द्वितीयशब्दः स्वनीडागतिप्रीतरुद्रासुकीर्तिस्तनाभोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमानद्विजिह्वाधिपाकल्प विस्फार्यमाणस्फटावाटिका रत्नरोचिश्चटाराजिनी राजितम् इति। पूर्वोक्तरीत्या यदा पक्षिराजः वैकुण्ठस्य श्रीमन्नारायणस्य वाहनं सन् शत्रुनाशं विधाय स्वनीडं प्राप्तवान् आसीत्, तदा स्वनीडागतिः नाम स्वगृहप्राप्तिः, तेन प्रीतरुद्रासुकीर्ति, प्रीते सन्तुष्टे रुद्रासुकीर्ति इति गरुडस्य पत्नीद्वयं। तयोः स्तनाभोगगाढोपगूढ, तयोः आलिङ्गनेन, स्तनस्पर्शेन स्फुरितः, रोमाञ्चितः, अनेन लोमहर्षेण तस्य शरीरात् पिच्छाः विस्फारिताः जाताः इति। पूर्वोक्तरीत्या अयं पन्नगनद्धः अर्थात् सर्पैः आविष्टः आभरणवत् सर्पाः एव ध्रियते अनेन। अतः पिच्छाः तस्य विस्फारिताः, तदा ते कण्टका इव सर्पाणां शरीराणि भेदयन्ति स्म। अत एव अग्रे उच्यते कण्टकव्रातवेधव्यथावेपमानाः। तस्य पिच्छानां वेधनेन, विदारणेन, व्यथा अथवा शरीरबाधा जायते, अनया बाधया वेपमानाः, कम्पमानाः। द्विजिह्वाधिपाकल्पविस्फार्यमाण स्फटावाटिका, अस्य शब्दस्य अर्थः कः? द्विजिह्वाधिपाः सर्पश्रेष्ठाः,
आकल्पशब्दस्य अत्र आभरणम् अर्थः। द्विजिह्वाधिपः सर्पश्रेष्ठा एव तस्य आभरणम्। इदं पूर्वमप्युक्तं पन्नगनद्धाये इत्यत्र। ते भयेन विस्फार्यमाणस्फटावाटिका स्वस्वफटां विस्फारयन्तः सन्ति। बाधया कम्पमानाः सन्तः सर्पाः तेषां स्फटां विस्फारयन्तः सन्ति। तत्र बहवो सर्पाः सन्ति इत्यनेन समूहः वाटिका इतिवत् तदुक्तं विस्फार्यमाणस्फटावाटिका इति। रत्नरोचिश्छटाराजी सर्पाणां फटस्य उपरि रत्नानि भवन्ति अथवा प्रत्येकं सर्पस्य एकं रत्नं भवति पटस्य उपरि इति कविसमयः। यदा सर्पाणां स्फटाः विस्फारिताः तदा तेषां शिरसि विद्यमानमणयः प्रकाशन्ते। तेषां मणीनाम् आलोकः प्रकाशः रत्नरोचिश्छटाराजी शब्देन उक्तः। तेन प्रकाशेन नीराजितं प्रदीपितः जातः गरुडः। कान्तिकल्लोलिनी प्रकाशयति नदीप्रवाहेन एवं राजितं प्रकाशितम्। एतादृशम् ईडे स्तौमि इति। तात्पर्यं तावत् निखिलवेदराशिरेव गरुडस्य नीडम् अर्थात् तस्य अधिष्ठानं गृहम् अर्थात् वेदस्वरूपम्। एवञ्च गजेन्द्रमोक्षप्रकरणोक्तरीत्या भगवतः स्वभक्तस्य रक्षणार्थं तत्र कृते यत्ने गरुड एव तस्य भगवतः सारथिः। एवं शत्रुसंहारेण उत्साहितं चकितं स्वस्वामिनं स्कन्धे आरोपयति गरुडः। एनमर्थं प्रकटयितुं पीठीकृतस्कन्धः इति पदमत्र रुचिरम्। एवं स्वामिना सह युद्ध्वा श्रान्त्या गृहागमनं भवति तस्य। तं गृहं प्रति एवम् आगच्छन्तं स्वपतिं दृष्ट्वा सन्तुष्टे तस्य पत्नी रुद्रासिकीर्ति इति पत्नीद्वयं तस्य। तयोः आलिङ्गनेन तस्य रोमाञ्चः जातः। रोमाः तस्य गरुडस्य विस्फारिताः। पूर्वोक्तरीत्या यदयं पन्नगनद्धः अतः तस्य रोमाञ्चनेन तस्य शरीरे विद्यमानान् सर्पान् प्रति ते रोमाः कण्टकायन्ते। एवं जातकण्टकभेदनेन व्यथाम् अनुभूयमानाः कम्पमानाः नागाः स्वफटां विस्फारयन्तः सन्ति। ते सर्पाः अनेकाः इत्यनेन तत्र विस्फारितनागानां वाटिका नाम समूहः दृश्यते। विस्फारितस्फटानाम् उपरि मणयः प्रकाशन्ते। एवं विविधमणिप्रकाशप्रवाहेन आरात्रीकृतः गरुडः नाम नीराजितः। तादृशं तं गरुडम् ईडे इति अस्य श्लोकस्य फलितार्थः। अत्र कान्तिकल्लोलिनी इत्यत्रापि कान्ति नदीप्रवाहवत् प्रवहति यत्र च प्रकाशः समधिकं भवति। अनेन नीराजितः आरात्रीकृतः इति। अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीढे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्तना भोगगाढोपगूढ स्फुरत्कण्टकव्रातवेधव्यथा वेपमानद्विजिह्वाधिपाकल्पविस्फार्यमाण स्फटावाटिकारत्नरोचिश्चटाराजिनीराजितं कान्तिकल्लोलिनी